अथ पुरुषो हवै नारायण कामयत प्रजा सृजे येति नारायण प्राणो जायते मनः सर्वेन्द्रियाणि च संवायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतय प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसव सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते वर्तन्ते नारायणे प्रलीयन्ते ॐ अथनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः यावा पृथिव्यौश्च नारायणः कालश्च नारायणः ईशश्च नारायणः ऊर्ध्वश्च निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देवेको नारायणः न द्वितीयोऽस्ति कश्चित् एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्ने ब्राह्मणे नम इति पश्चात् पञ्चाक्षराणि ये तद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अलप्रभव सर्वमायुरेति विन्दते प्राजापत्यगुं रागस्पोषं गौपत्यं ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेदाद्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति अनेकदा समभरं तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः भुवन लोकं गमिष्यति अचिरं परं पुण्डरीकं विज्ञानगणं तस्मात् तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणं कारणरूपमकार परब्रह्मो एतद सर्वशिरो यो धीते प्रातरधियानो रात्रिकृतं पापं नाशयति सायमधियानो दिवसकृतं पापं नाशयति आद्यं दिनमादित्याभिमुखो धियान पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति एवं वेद इत्युपनिषद् ओ